श्रीमयूरेशस्तोत्रम् ब्रह्मोवाच पुराणपुरुषं देवं नानाक्रीडाकरं मुदा मायाविनं दुर्विभाव्यं मयूरेशं नमाम्यहम् परात्परं चिदानन्दं निर्विकारं हृदि स्थितं गुणातीतं गुणमयं मयूरेशं नमाम्यहम् सृजन्तं पालयन्तं च संहरन्तं निजेच्छया सर्वविघ्नहरं देवं मयूरेशं नमाम्यहम् नानादैत्यनिहन्तारं नानारूपाणि बिभ्रतं नानायुधधरं भक्त्या मयूरेशं नमाम्यहम् इन्द्रादिदेवतावृन्दैरभीष्टतुमहर्निशम् सदसद्वयक्तमव्यक्तं मयूरेशं नमाम्यहम् सर्वशक्तिमयं देवं सर्वरूपधरं विभुं सर्वविद्याप्रवक्तारं मयूरेशं नमाम्यहम् पार्वतीनन्दनं शम्भो आनन्दपरिवर्धनं भक्तानन्दकरं नित्यं मयूरेशं नमाम्यहम् मुनिधेयं मुनिनुतं मुनिकामप्रपूरकं समष्टिव्यष्टिरूपं त्वां मयूरेशं नमाम्यहम् सर्वज्ञाननिहन्तारं सर्वज्ञानकरं शुचिं सत्यज्ञानमयं सत्यं मयूरेशं नमाम्यहम् अनेककोटिब्रह्माण्डनायकं जगदीश्वरम् अनन्तविभवं विष्णुं मयूरेशं नमाम्यहम् श्रीमयूरेश उवाच इदं ब्रह्मकरं स्तोत्रं सर्वपापप्रणाशनं सर्वकामप्रदं नृणां सर्वोपद्रवनाशनं कारागृहगतानां च मोक्षनं दिनसप्तकात् आधिव्याधिहरं चैव भुक्तिमुक्तिप्रदं शुभम् इति श्रीमयूरेशस्तोत्रं सम्पूर्णम्।